इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको युवराज भट्टराई। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना कतरदेशस्य अमीर शेख तमीम बिन हमद अल थानीत्यमुना साकं कृता द्वैपाक्षिकी मन्त्रणा। भारत यूएई देशाभ्यां कार्यनीतिक साहमत्यस्य वर्धनार्थं कृतानि महत्वपूर्णानि हस्ताक्षराणि। केन्द्रीय गृहमन्त्री अमित शाह जम्मूकश्मीरे नूतनानाम् आपराधिक विधिनियमानां कार्यान्वयनार्थं समनुष्ठितं समीक्षोपवेशनम् अध्यक्षितवान्। प्रशासनेन सर्वकारीय वेबफलकेषु आभासीय मञ्चेषु च समरूपताम् आपादयितुं डिजिटल ब्रांड मैनुअल इति आभासीयोत्पाद अभिज्ञान विधानं प्रख्यापितम्। महिला प्रीमियर लीग क्रिकेट क्रीडायाम् अद्य गुजरात जायंट्स दलस्य स्पर्धा मुम्बई इंडियन्स दलेन साकं भविष्यति वडोदरायाम्। अपि च FIH प्रो लीग हाकी क्रीडा स्पर्धायां भारतीय पुरुषदलम् अद्य सायं भुवनेश्वरे जर्मनी दलेन, महिला दलं च स्पेन दलेन साकं स्पर्धिष्येते। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना अद्य नवदिल्ल्यां कतरदेशस्य अमीर शेख तमीम बिन हमद अल थानी इत्यनेन साकं द्वैपाक्षिकं मन्त्रणोपवेशनम् आचरितम्। अस्मिन् उपवेशने भारतस्य पक्षतः विदेशमन्त्री डॉक्टर S जयशंकरः, वित्तमन्त्री निर्मला सीतारामन्, वाणिज्योद्योगमन्त्री पीयूष गोयलः, राष्ट्रिय सुरक्षा सम्मर्शदाता अजीत डोभालः, अन्ये च वरिष्ठाः अधिकारिणः उपातिष्ठन्त। उपवेशने कतर देशस्य मन्त्रिणां वरिष्ठाधिकारिणां च एकम् उच्चस्तरीयं प्रतिनिधिमण्डलमपि उपस्थितमासीत्। उपवेशनात् पूर्वं प्रातः अमीरस्य राष्ट्रपति भवनस्य प्राङ्गणे औपचारिकरूपेण स्वागत सपर्यापि सम्पन्ना आसीत्। एतस्मिन् अवसरे राष्ट्रपतिः द्रौपदी मुर्मू, प्रधानमन्त्री मोदी, अन्ये च नैके केन्द्रीय मन्त्रिणः उपस्थिताः आसन्। अत्रावसरे उभाभ्यामपि नेतृभ्यां भारत कतरयोः सम्बन्धानां सुदृढीकरणार्थं प्रतिनिधिमण्डलस्तरीयं सम्भाषणं साधितम्। अस्य मन्त्रणोपवेशनस्य अवसरे प्रधानमन्त्री मोदी अमीर शेख तमीमश्च विभिन्न क्षेत्रेषु सहयोगस्य संवर्धनार्थं भृशं परिचर्चां कृतवन्तौ। एताभ्यां व्यापार, निवेश, ऊर्जा, सुरक्षा सदृशेषु प्रकरणेषु विस्तारेण परिचर्चा कृता। अत्रान्तरे भारत यूएई देशाभ्यां कार्यनीतिक साहमत्यस्य संवर्धनार्थमपि महत्वपूर्णानि हस्ताक्षराणि सन्ति विहितानि। प्रधानमन्त्रिणा मोदिना एतद् उपवेशनम् अद्भुतम् इति प्रतिपाद्य प्रोक्तं यत् एतत् भारत कतर देशयोः मध्ये सम्बन्धान् सुदृढीकर्तुम् एकः महत्वपूर्णः पदक्षेपः अस्ति। केन्द्रीय गृहमन्त्री अमित शाह अद्य जम्मूकश्मीरे नूतनापराधिक विधिनियमानां कार्यान्वयनार्थं नवदिल्ल्याम् एकं समीक्षोपवेशनम् अध्यक्षितवान्। अस्मिन् समीक्षोपवेशने जम्मूकश्मीरस्य उपराज्यपालः मनोज सिन्हा वर्यः, मुख्यमन्त्री उमर अब्दुल्लाह, वरिष्ठाः अधिकारिणश्च सम्मिलिताः अभूवन्। उपवेशने जम्मूकश्मीरे आरक्षिबलस्य, कारागाराणाम्, आपराधिकाभियोजनस्य, विभिन्नानां नूतनानां प्रावधानानां कार्यान्वयनस्य, तेषां वर्तमानस्वरूपस्य च समीक्षा विहिता। उपवेशनस्यानन्तरं सञ्चारमाध्यमानां वार्ताहरैः साकं सम्भाषमाणः मुख्यमन्त्री उमर अब्दुल्लाह प्रावोचत् यत् एतेषां नूतन विधिनियमानां विषये जम्मूकश्मीरस्य जनेषु जागरूकतावर्धनार्थं प्रयासाः करिष्यन्ते। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। महाकुम्भस्य पवित्रे पावने अवसरे अपारोत्साहेन श्रद्धालवः त्रिवेणी संगमे पुण्यस्नानम् आचरन्तः सन्ति। श्रूयतां तावत् अस्माकं वार्ताहरायाः कुम्भविवरणम्।
महाराष्ट्रस्य नासिकतः वरिष्ठाधिकारिणां 20 सदस्ययुतदलं 27,200तमे वर्षे भविष्यमाणस्य नासिक त्र्यम्बकेश्वर कुम्भस्य सज्जतायै प्रयागराजे महाकुम्भस्य अध्ययनं करिष्यति। दलमिदं ह्यः प्रयागराजं सम्प्राप्तम्। अथ इदं महाकुम्भे उत्तरप्रदेश प्रशासनेन कृतानां प्रबन्धनानां विभिन्न व्यवस्थानां च निरीक्षणं करिष्यति। अस्माकं वार्ताहरेण संसूचितं यत् अत्रत्य अनुभवं नासिक कुम्भस्य आयोजनाय प्रयुज्यते। अस्य दलस्य नेतृत्वं नासिक विभागायुक्तः प्रवीण गेडम इत्येषः करोति। अनेन सह नासिकस्य जनपदाधिकारी जलज शर्मा तथा च आरक्षि महानिरीक्षकः दत्तात्रेय करालेः स्तः। इदं दलं राज्य प्रशासनेन कृतानाम् उपक्रमाणाम् अध्ययनाय अद्य श्वः च महाकुम्भस्य विभिन्नानां स्थलानां यात्रां करिष्यति। विशेषतया जनसम्मर्दस्य नियन्त्रणम्, आपत्काल प्रतिक्रियाः, यातायातं, परिवहनं, नौकाश्रयं, नदी जल प्रबन्धनं, स्वास्थ्य चिकित्सा व्यवस्था, आवासं, स्वच्छता, अपशिष्ट प्रबन्धनं, पेयजल, शौचालय, सौविध्यम् इत्येतेषां स्थितीनाम् अध्ययनं करिष्यति। श्री गेडम इत्येषः अवदत् यत् अस्य वर्षस्य प्रयागराज महाकुम्भस्य प्रबन्धनम् अद्वितीयम्, अनुकरणीयं च अस्ति। संस्कृतवार्ताकक्षतः ऋचा झा। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य स्वामिनो रामकृष्ण परमहंसस्य जन्मजयन्त्याः अवसरे तस्मै श्रद्धाञ्जलिं समर्पयत्। सामाजिक सञ्जालीय सन्देशे श्री मोदी प्रावोचत् यत् स्वामिनो रामकृष्ण परमहंसस्य मातरं कालिकां प्रति सुदृढा भक्तिरेव तस्य अनुयायी जनेषु भृशं प्रभावम् अजनयत्। अमुना श्रीमातुः चरणयो नैजं जीवनं समर्पितम् आसीत् इत्यपि प्रोक्तम्। श्रूयतां तावत् मोदिनो वक्तव्यम्। स्वामी रामकृष्ण परमहंस एक ऐसे संत थे जिन्होंने मां काली के चरणों में अपना सर्वस्व समर्पित कर दिया था। वो कहते थे, ये संपूर्ण जगत मां की चेतना से व्याप्त है। इसी चेतना और शक्ति के एक पुंज को स्वामी विवेकानंद जैसे युग पुरुषों के रूप में स्वामी रामकृष्ण परमहंस ने प्रदीप्त किया था। मैं गुरुदेव रामकृष्ण परमहंस जी को उनके श्री चरणों में प्रणाम करता हूँ। प्रशासनेन अद्य डिजिटल ब्रांड इत्यस्य आभासीय उत्पादनस्य अभिज्ञानार्थं मैनुअल विधानं प्रख्यापितमस्ति। यस्योद्देश्यः प्रशासनस्य वेब फलकानां डिजिटल प्लेटफॉर्म इति आभासीयाङ्कीय मञ्चानां च एकरूपतायाः आपादनं वर्तते। सूचना प्रौद्योगिकी राज्यमन्त्री जितेन्द्र प्रसादः नवदिल्ल्याम् अद्य मैनुअल आख्यं विधानं प्रवर्तितवान्। अस्य मैनुअल विधानस्य माध्यमेन सर्वकारेण सर्वकारीयेषु आभासीयेषु मञ्चेषु समानदृश्याभिज्ञानस्य स्थापनार्थम् एका महती मार्गसन्दर्शिका विरचितास्ति। एतद् मैनुअल विधानं सर्वकारीय वेब फलकेषु आभासीय मञ्चेषु च एकरूपता प्रतिपादनार्थं साहाय्यम् आचरिष्यति। अथ च सर्वत्र सर्वकारस्य आभासीयाम् उपस्थितिम् अपि सुदृढीकरिष्यति। एतस्मिन् अवसरे जितेन्द्र प्रसादः प्रोक्तवान् यत् भारतं प्रधानमन्त्रिणो नरेन्द्र मोदिनो नेतृत्वे IT महाशक्तिरूपेण समुदेति। अमुना विश्वासः व्यक्तीकृतः यत् एषः महत्वाकांक्षी उपक्रमः देशस्य आभासीय पारिस्थितिकीयं तन्त्रं सुदृढं कृत्वा प्राविधिकं नवाचारं वर्धयिष्यति। UPSC, IIT, JEE, CBSE, ICSE सन्निभानां प्रतिष्ठित परीक्षाणां शीर्षस्थानभाजनीभूतैः प्रत्याशिभिः परीक्षा पे चर्चा इति कार्यक्रमस्य अष्टमे अन्तिमे च संस्करणे निज निज सफलतानां कथाः अद्य विनिमयीकृताः। अथ च क्रीडावार्तायां हॉकी FIH प्रो लीग इत्येतस्यां क्रीडास्पर्धायां भारतीय पुरुषदलं जर्मनीदलं सम्मुखीकरिष्यति। सहैव अद्य सायंकाले ओडिशायाः भुवनेश्वरस्य कलिंग हॉकी क्रीडाङ्गणे भारतीय महिला दलं स्पेन दलं सम्मुखीकरिष्यति। भारतीय पुरुषदलस्य नेतृत्वं हरमनप्रीत सिंह करोति। विमेन्स प्रीमियर लीग क्रिकेट क्रीडायां सायंकाले तस्मिन्नेव स्थाने गुजरात जायंट्स दलं मुम्बई इंडियंस दलं सम्मुखीकरिष्यति। इति वार्ताः।